व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फुटिरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यमिति पटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सर्वे सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यमिति पटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं माहेश्वरसूत्राणाम् उपरि या नन्दिकेश्वरकाशिका वर्तते तस्य ग्रन्थस्य व्याख्यानं चलति। एवोङ् इति सूत्रपर्यन्तं तद्व्याख्यानं सञ्जातं, यत्र च एकारेण तत्र तस्य मायायुक्तस्य तस्य ईश्वरस्य ज्ञानं भवति यत् तमासीत् आकारः अक्षरात्मकः ई मायायुक्तः सन् यः स एव उज्ञानरूपः प्रज्ञानात्मा सर्ववस्तूनाम् एकत्वं तत्र सिद्ध्यति। एवं रूपेण तादृशः विचारः कश्चन ह्यस्तने सञ्जातः। अद्य अय्यौच् इति सूत्रविषये तत्र व्याख्यानं भवति। अय्यौच् ब्रह्मस्वरूपः सन् जगत् स्वान्तर्गतं ततः इच्छया विस्तरं कर्तुम् आविराशीन् महामुनि। अत्र वदति अय्यौच् कीदृशः वर्तते तो ब्रह्मस्वरूपः सन् स्वान्तर्गतं तो ब्रह्मस्वरूपः सन् ततः स्वान्तर्गतं जगत् इच्छया विस्तारं कर्तुम् आविरासीत्। अर्थात भगवान कीदृशः वर्तते सः ब्रह्मस्वरूपः वर्तते। अय्यौच् इति ब्रह्मस्वरूपः। एतस्य तात्पर्यम् अय्यौच् इति तात्पर्यं किं वर्तते तदुच्यते। ब्रह्मस्वरूपः सन् सः शब्द ब्रह्म स्वान्तर्गतं जगत् ततः इच्छया विस्तरं कर्तुम् आविराशीत्। अयम् अर्थः कथं भवति एतस्मिन् विषये उपमन्युः प्रतिपादयति यत् ततः स्वान्तर्गतं जगत् विस्तारयितुम् इच्छुः ऐ आदिशक्ति ऐ इत्यस्य आदिशक्तियुक्तः अक्षररूपः परब्रह्म। अत्र दीर्घः आकारः दीर्घः ईकारः तयोः सन्धौ सति तत्र ऐकारः भवति। ऐकारः इत्यस्य अर्थः वदति ऐ आदिशुक्तः आदिशक्तियुक्तः अक्षरः। पूर्वसूत्र अर्थात एवं सूत्रगत यः आकारः इकारः तयोः अकार इकारयोः यदा दीर्घेण योगः तदा ऐकारः इति स्वरूपं भवति। तस्य एकत्वमपि जायते, तद्भिन्नत्वं न भवति। अर्थात यथा ऐ इत्यस्य पृथक् वर्णत्वं वर्तते तथैव अत्रापि यदा सः आदिशक्तियुक्तः ईश्वरः भवति अक्षरः भवति सः तत्र तादृशः आदिशक्तः युक्तः ईश्वरः
यदा ऐकारत्वमिति स्वरूपं प्राप्नोति और एकत्वं च भजते एवं रूपेण तस्य तात्पर्यम्। एवमेव सम्यग्ज्ञानस्वरूपः परमेश्वरः सः दीर्घ आकारेण दीर्घ उकारेण युक्तः यदा औकारत्वं प्राप्नोति तदा तस्य किं स्वरूपं भवति? प्रज्ञानात्मा माया संबलितः सः आकारः यह स एव उ अर्थात तत्र उ इति आविर्भवति। अर्थात स प्रज्ञानात्मा परब्रह्म स्वान्तर्गतं संपूर्णं जगत् आविर्भावयति एवं रूपेण अयौच इति सूत्रस्य स्वरूपम्। तात्पर्यं किं जातं? यत् पूर्वं तत्र अयुणिति सूत्रे तस्य परमात्मनः स्वरूपम् उक्तं यत् आकारः ब्रह्मरूपः निर्गुणः यदाचित् कलां शक्तिम् इम रूपाम् आश्रयति तदा सगुणः भवति। अर्थात तादृशं स्वकीयं तत्र स्वेन तत्र जगत् उत्पादयति। रेलिकित्येन तस्य स्वरूपं तद्भिन्नं भवति। रीति परमेश्वरः लीति मायाख्या मनोवृत्तिम् आश्रित्य तत्र स्वं स्वरूपं दर्शयति। एवं रूपेण तादृशं ज्ञानं विलीकित्यनेन भवति। एवं इत्यनेन मायायुक्तः सः ईश्वरः तत्र एकत्वं सम्प्राप्य सर्वभूतानां साक्षी भवति। अतएव तस्य एकत्वं सिद्ध्यति। अयौच इत्यनेन सः एकत्वं सम्प्राप्तः सः अक्षरः ब्रह्मस्वरूपः सः स्वान्तर्गतं यज्जगत् वर्तते तज्जगत् विस्तारयति स्वेच्छया। एवं रूपेण अयुच् इत्यस्य सूत्रस्य स्वरूपं वर्तते इति प्रतिपादितं तत्र नन्दिकेश्वरेण एतस्मिन् विषये। अतएव तत्र अग्रेपि अत्र टीकाकारः यः वर्तते उपमन्युः सः कथयति उकारज्ञानसंयोगात् सर्वसम्भूतिरिष्यते। उकारज्ञानसंयोगात् सर्वसम्भूतिः इष्यते। एवं रूपेण तत्र औ इति विषये प्रतिपादयति। प्रणवेन जगद्व्याप्तं मायायाम् अवतिष्ठते। तो प्रणवेन जगद्व्याप्तम् अर्थात तस्य यत् स्वरूपं वर्तते तत् प्रणवेन सम्पूर्णं जगत् स्वकीय मायायां तत्र जगद्व्याप्य मायायाम् अवतिष्ठते इत्यर्थः। अत्र अपरोपि कश्चन विचारः अत्र दत्तः वर्तते यत् तत्र ह्रस्वः अकारः दीर्घः अकारः ह्रस्वः इकारः दीर्घः इकारः ह्रस्वः उकारः दीर्घः उकारः एवमेव ह्रस्वः ऋकारः दीर्घः ऋकारः लृकारः ह्रस्वः ए ओ ऐ औ एवं रूपेण तत्र तस्य स्वरूपं भवति। अत्र एवं भूतः एते 13 अक्षराः भवन्ति। तो एवं 13 वर्णात्मकः तत्र प्रकृतिः भवति एतस्य भगवतः अक्षरस्वरूपस्य ब्रह्मणः। स एव ब्रह्म शिवात्मकोऽपि तत्र कथ्यते। एवं रूपेण कदाचित् तस्य 14 भेदापि भवितुमर्हन्ति। तो एवं 14 रूपात्मकं तद्ब्रह्म स्वं 14 भुवनत्वेन 14 चक्रत्वेन 14 भेदत्वेन परिणमयति इति तत्र सम्पादितं कथितं वर्तते आगमादि शास्त्रेषु। तथा अत्र किञ्चित् टीकायां दत्तमपि वर्तते तत्त्वमत्र महेशानि मम रूपं त्वमेव हि
चतुर्दशात्मकं चक्र तव चक्रमितीरितं त्रयोदशात्मकं तुर्यमावयोर्मन्त्रमम्बिके उच्छूनकाले बिन्द्वात्मा तस्मादक्षरसम्भवः बिन्दुस्फोटनमात्रेण वर्णानां च समुद्भवः तस्मादाकाशमुख्यानि भूतानि समजायत बिन्दुश्रीचक्रराजस्य परब्रह्मात्मकन्त्विति चतुर्दशात्मकं पश्चात् चक्राकारेण संभवः उत्पन्न भुवनान्यत्र चतुर्दश चतुर्दश एवं रूपेण तत्र प्रतिपादितमस्ति। पंचमं सूत्रं वर्तते हैवर्ट् इति। हैवर्ट् इति यत् सूत्रं वर्तते अनन्तरं लण् इति सूत्रं वर्तते। अनेन पंचमहाभूतानां समुत्पत्तिः जायते। भूतपञ्चकमेतत् ह्यवरट् भूतपञ्चकमेतस्मात् हयवर्ण महेश्वरात् व्योमवाव्यम्बु वह्न्याख्यो भूतान्यासीत् स एव हि। सः परमात्मा यः वर्तते स हैवर्ट् रूपः महेश्वरः यः तस्मात् पंचभूतानि जायन्ते। व्योमं वायुः जलं वह्निः पृथ्वी। तो केन वर्णेन कस्य या कस्मात् वर्णात् कस्य समुत्पत्तिः भवति इत्यपि तत्र चिन्तितं वर्तते। अकाराद् व्योम संज्ञश्च यकाराद् वायुरुच्यते रकाराद् वह्निस्तोयं तु वकारादिति शैवभाक्। भगवता शिवस्य वाणी वर्तते यत् हकार वर्णात् व्योमस्य उत्पत्तिः, वकारात् वर्णात् वायोरुत्पत्तिः, रकारात् वर्णात् वह्नेः उत्पत्तिः। एवं रूपेण तत्र रकारात् वह्नेः उत्पत्तिः, वकारात् जलस्य उत्पत्तिः, रकारात् वह्निः तोयं तु वकारिति शैववाक्। भगवतः शिवस्य इयं वाणी वर्तते। एवं हैवर्ट् इत्यनेन एतेषां चतुर्णां भूतानां समुत्पत्तिर्जायते। अनन्तरं लण् इति सूत्रं। तो लण् इत्यत्र लकारेण पृथ्वी तत्त्वस्य समुत्पत्तिः भवति। तथा प्रतिपादयत्यपि काशिका नन्दिकेश्वर काशिकायां प्रतिपादते। नन्दिकेश्वरः प्रतिपादयति आधारभूतम् आधारभूतं भूतानाम् अन्नादीनां च कारणम् अन्नाद्रेतस्ततो जीवः कारणत्वात् लण् इतीरितम्। अस्य किं तात्पर्यम्? भूतानाम् आधारभूतम्। तो भूतानाम् आधारभूतं किं भवति? अन्नादीनां च कारणम्। अन्नानि यस्याः उत्पद्यन्ते सा का भूमिः पृथ्वी। सर्वभूतानां प्राणिनाम् आधारभूता सा वर्तते। चेत् पृथ्वी न स्यात् तर्हि अस्माकं समेषां जीवानां तत्र कुत्र स्थितिः स्यात्? अतः या भूमिः अदेव तत्र पृथ्वी मातापि कथ्यते। भूमिर्माता पुत्रोऽहं पृथिव्याः एवं रूपेण तत्र वेदे प्रतिपादितं वर्तते भूमिसूक्ते। तो भूतानाम् आधारभूतं समेषां भूतानाम् आधारभूतं या वर्तते आधारभूता वर्तते। सर्वाणि अन्नानि तत एव उत्पद्यन्ते इति कृत्वा अन्नादीनां च कारणम्।
कारणं वर्तते। तो अन्नेन किं भवति? अन्नात् रेतः। यदा अन्नस्य भक्षणं जीवाः कुर्वन्ति तदनन्तरं तस्य यत् सूक्ष्मं स्वरूपं तद्वीर्यं जायते, रेतः। तस्मात् जीवः, तस्मात् तत्र सन्ततेरुत्पत्तिर्भवति। अतएव तत्र अन्नं यद् वर्तते तज्जीवानाम् उत्पत्तौ कारणं भवति। अतएव तस्य लण् इति स्वरूपं जायते, अर्थात् पृथ्वी तत्त्वस्य बोधनं लण् घटकेन लकारेण भवति। अतएव तत्र प्रतिपादयत्यपि एतस्य तात्पर्यम् उपमन्युः भूतानां प्राणिजातानाम् उद्भिज स्वेदज जरायुजाण्डजादीनां प्रधान कारणत्वात् आधारभूतं पृथ्वी एवं रूपेण प्रतिपादितं। तो पृथ्वी तत्त्वस्य लकारात् समुत्पत्तिः भवति। अनन्तरं तत्र यमगणनं। यमगणनम् अत्र वर्गपञ्चमाः वर्णाः सन्ति। एतेभ्यः कस्य समुत्पत्तिर्भवति? पञ्चतन्मात्राणां शब्दस्पर्शरूपरसगन्ध एताः एते पञ्चतन्मात्रापदवाच्याः वर्तन्ते। शब्दस्पर्शौ रूपरसगन्धाश्च यमगणनं व्योमादीनां गुणाहेते जानीयात् सर्ववस्तुषु। शब्दः शब्दगुणकम् आकाशम् इति शब्दः आकाशस्य गुणः, एवं स्पर्शः वायोर्गुणः, रूपं तेजसः गुणः, रसः जलस्य गुणः, गन्धः पृथिव्याः गुणः। तो एतेषां समेषाम् उत्पत्तिः तत्र यमगणन। यथा अत्र यकारात् शब्दस्य, मकारात् स्पर्शस्य, ङकारात् रूपस्य, णकारात् रसस्य, नकारात् गन्धस्य समुत्पत्तिर्भवति इति वक्तुं शक्यते क्रमशः। व्योमादीनां गुणाः हेते जानीयात्। तो एते गुणाः सर्ववस्तुषु भवन्ति। अर्थात यह जीवः वर्तते तो प्रकृतौ ये गुणाः यानि यानि कार्याणि भवन्ति तत्सर्वं प्रत्येकं जीवेषु भवन्ति, तेषां शरीरे भवन्ति इति कृत्वा तादृशविचारः। अतएव एतादृशम् उक्तं वर्तते। अत्र अतएव लिखितम् अत्र पञ्चवर्गेषु अन्तिमवर्णाः शब्दस्पर्शादयो गुणाः इत्यपि तत्र तन्त्रोक्तप्रकरणे एतस्य उद्घाटनं वर्तते। एवं एतेषां समुत्पत्तिः कथिता। अनन्तरं झभय घटदश इति सूत्रद्वये विचारः वर्तते। तत्र नन्दिकेश्वर काशिकायां कथितमस्ति, वाक्पाणी च झभायासीत् विराट रूपं चिदात्मनः सर्वजन्तुषु विज्ञेयं स्थावरादौ न विद्यते वर्गाणां तुर्यवर्णाये कर्मेन्द्रिय पदाहिते घटदश सर्वभूतानां पादपायु उपस्थकः कर्मेन्द्रिय गणाह्येते जाता हि परमार्थतः। पंचकर्मेन्द्रियाणि भवन्ति। वाक् पाणि पाद पायुपस्थ। तत्र वाक् पाणि इति कर्मेन्द्रिये सर्वजन्तुषु भवन्ति भवतः, किन्तु स्थावरादौ न भवतः। यथा पूर्वम् उक्तमासीत् यत् ये प्राणिनः सन्ति अस्माकं तत्र एतस्मिन् जगति तत्र चत्वारः प्राणिनः भवन्ति। तेषां तथा कथनमपि पूर्वमागतं वर्तते। ते चत्वारः प्राणिनः कथं भूताः? तत्र उद्भिज, स्वेदज, जरायुज, अंडज
उद्भिज इत्युक्ते ये वृक्षाः पर्वताः सन्ति ते उद्भिज इत्यत्वेन तेषां ग्रहणं जायते। ये तत्र जूकादयः ये तत्र स्वेदेन येषाम् उत्पत्तिर्भवति, अन्येषु यानि कीटानि भवन्ति, अस्माकं शरीरे वस्त्रादौ च यानि कीटानि भवन्ति तानि सर्वाणि स्वेदजानि वर्तन्ते। स्वेद एवमेव तत्र जरायुज, तत्र जरायुज अर्थात यत् गर्भस्थितौ यत् आवरणं भवति शिशोः तदावरणमेव जरायु कथ्यते। तस्मात् उत्पन्नत्वात् सः प्राणिः जरायुजः कथ्यते। अनन्तरं तत्र जरायुज अंडज, अंडात् यस्य समुत्पत्तिर्भवति। जरायु इत्यनेन मनुष्याः पशवः, सर्वे मनुष्याः सर्वे पशवः एतेषां समुत्पत्तिः जरायु इत्यनेन भवति, इत्यस्मात् भवति इति कृत्वा एते सर्वेपि तत्र पशवः, सर्वेपि मानवः, अपि च मानवसदृशाः ये अन्ये केऽपि जीवाः, पशुसदृशाः ये अन्ये केऽपि जीवाः, तेषां समेषाम् उत्पत्तिः जरायुतः भवति इति कृत्वा ते जरायुजाः वर्तन्ते। अंडजाः येषाम् अंडात् समुत्पत्तिर्जायते। एवं भूता एते सन्ति। समेऽपि सरीसृपाः, समेऽपि पक्षिणः, समेऽपि जलचराः, एतेषां समेषाम् उत्पत्तिः तत्र अंडात् भवति इति कृत्वा एते सर्वे प्राणिनः अंडजाः कथ्यन्ते। तत्र स्थवरादौ न विद्यते, स्थरावदौ वाक् पाणी न भवतः। तत्र वाक्पाणी इत्यस्य तात्पर्यं स्थावरादौ इति कथनेन कस्य न भवति इति कृत्वा तत्र ये उद्भिजाः सन्ति, ये स्वेदजाः सन्ति, तो उद्भिजानां स्वेदजानां एतेषां वाक्पाणी न भवतः इति एतस्य तात्पर्यं। किन्तु ये सन्ति अंडजाः सन्ति, जरायुजाः सन्ति, एतेषु तत्र वाक्पाणी भवतः इति कृत्वा अस्थावरादो न विद्यते। यद्यपि आदिति कथने समेषां ग्रहणं भवितुमर्हेत्, किन्तु स्थावरादौ इत्यत्र आदिपदेन केवलं तत्र श्वेद प्राणिनां ग्रहणं भवति। वर्गाणां तुर्यवर्णानां ये कर्मेन्द्रिय पदाहिते घटधः सर्वभूतानां पादपायु उपस्थकः कर्मेन्द्रिय गणा हेते जाता ही परमार्थता। तो वर्गाणां तुर्यवर्ण अर्थात चतुर्थ वर्ण झ भ घ झ भ घ ढ ध, एते ये पंचवर्णाः सन्ति तेभ्यः पंचकर्मेन्द्रियाणि जायन्ते। यथा पूर्वं झ भ इत्याभ्यां पाक्पाणि तस्य विचारः पूर्वं सञ्जातः। घ ढ ध इत्यस्मात् पाद पायु उपस्थाः जायन्ते। तो वाक्पाण पाद पायु उपस्थाः एतानि तत्र पंचकर्मेन्द्रियाणि सन्ति, तेषां तत्र समुत्पत्तिः भवति एतेभ्यः चतुर्थवर्णेभ्यः। तो अत्र एतेषां तत्र वर्णेभ्यः एतेभ्यः कथं तत्र एतेषां स्वरूपं भवितुमर्हति इति यदा उच्यते तदा तत्र यतोहि एते सर्वे वर्णाः परब्रह्म शक्ति विशेषाः सन्ति इति कृत्वा एतेभ्यः तेषाम् आविर्भावः भवितुमर्हति जायते। तो एवं
अग्रेपि तत्र जवगडस्य विषये कथ्यते श्रोत्रत्वं नयन घ्राण जिह्वाधीन्द्रिय पंचकम सर्वेषामपि जंतूनां मीरितं जवगडदश। अर्थात जवगडद इति वर्ग तृतीया ये वर्णाः सन्ति तेभ्यः श्रोत्र त्वचा नयने घ्राणे घ्राणेन्द्रियं जिह्वा जिह्वा इत्यनेन तत्र रसनेन्द्रिय इत्यर्थः। तो धीन्द्रिय पंचकम धीन्द्रिय नाम ज्ञानेन्द्रिय पंचकम एतत् समुपजायते। अत्र यानि तत्र ज्ञानेन्द्रियाणि श्रोत्रत्वं नेत्र घ्राण जिह्वानि एतेषां सर्वेषां जिह्वा इत्यनेन यथा कथनं रसनेन्द्रियस्य ज्ञानं भवति इति कृत्वा एतेषां समुत्पत्तिर्जायते। खफ छठत चटत एतेभ्यः तत्र वर्ग द्वितीय वर्णेभ्यः अथ च वर्ग प्रथम वर्णत्रयेभ्यः वर्णत्रयात् कस्य समुत्पत्तिर्भवति इति विषये उच्यते। प्राणादिपंचकं चैव मनोबुद्धिरहंकृति बभूव कारणत्वेन ख फ छ ठ थ चट तव वर्ग द्वितीय वर्णोत्थाः प्राणाद्यः पंचवायवः मध्य वर्गत्रयाज्जातः अंतःकरणवृत्तयः। अर्थात प्राणापान व्यान उदान समान एते ये पंच प्राणाः सन्ति तेषाम् उत्पत्तिः मनसः उत्पत्तिः बुद्धेः उत्पत्तिः अहंकारस्य उत्पत्तिः खफ छठ चट तौ इति सूत्रात् भवति। कस्मात् वर्णात् कस्य समुत्पत्तिः इत्यपि तत्र चिन्तयति ग्रन्थकारः। वर्ग द्वितीय वर्णोत्थाः प्राणाख्याः पंचवायवः अर्थात ख फ छ ठ थ इति वर्णेभ्यः क्रमशः तत्र प्राणस्य अपानस्य व्यानस्य उदानस्य समानस्य एतेषां तत्र समुत्पत्तिर्भवति। अनन्तरं ये त्रयः वर्णाः सन्ति च ट त एतेभ्यः चकारात् मनः टकारात् बुद्धेः तकारात् अहंकारस्य समुत्पत्तिः जायते इति एतेषां विवरणं वर्तते। अनन्तरं कपय इति सूत्रं वर्तते। तत्रोच्यते पुरुषां प्रकृतिं चैव सर्वेषामेव निश्चितं सम्भूतमिति विज्ञेयं कपाभ्याम् इति निश्चितम्। तत्र ककारात् प्रकृतेः पकारात् पुरुषस्य समुत्पत्तिर्भवति। प्रकृतिं पुरुषं सर्वेषामेव निश्चितं सम्भूतमिति विज्ञेयं कपाभ्याम् इति निश्चितम्। तो ककारेण प्रकृतेः पकारेण पुरुषस्य समुत्पत्तिर्भवति। तो एवं एतेषां तत्र सृष्टेः स्वरूपं तिष्ठति किन्तु सृष्टेः व्यवस्था गुणत्रयं विना न भवितुमर्हति इति कृत्वा सशशर इति सूत्रं वर्तते। तस्यापि व्याख्यानं विदधाति ग्रन्थकारः। सत्त्वं रजस्तम इति गुणानां त्रितयं पुरा समाश्रित्य महादेवः सशशर क्रीडति प्रभुः। अर्थात् सत्त्वगुणः रजोगुणः तमोगुणः इति त्रयः गुणाः ये सन्ति अतएव संपूर्णा सृष्टि त्रिगुणात्मिका कथ्यते। एते च गुणाः प्रकृतेः वर्तन्ते। प्रकृतिः एतान् गुणान् समाश्रित्यैव पुरुषसाहाय्येन सृष्टिं विदधाति इति सर्वमपि सम्यक्तया सांख्यदर्शने प्रतिपादितं वर्तते। तद्रूपेण अत्रापि किञ्चित् वदति। शकारात् राजसं रूपं तालव्य शकारेण तत्र राजसस्य रूपस्य समुत्पत्तिर्भवति। शकारात् तमसोद्भवः मूर्धन्येन
षकारेण तामस गुणस्य उत्पत्तिर्भवति सकारात् सत्त्वसम्भूतिः इति त्रिगुण संभवः। सकारात् दन्त्य सकारात् सत्त्वगुणस्य समुत्पत्तिर्भवति एवं रूपेण अनेन गुणत्रयाणां तत्र समुत्पत्तिः गुणत्रयस्य समुत्पत्तिः गुणत्रयाणां गुणत्रयस्य समुत्पत्तिः अत्र कथिता वर्तते। अत्र केवलम् अन्त्यं सूत्रम् अवशिष्टं वर्तते हल इति। तस्य किं तात्पर्यम्? यतो हि हकारस्य विवेचनं पूर्वं हैवर्ट् इति सूत्रे जातं। तत्र हैवर्ट् सूत्रेण पंचमहाभूतानां समुत्पत्तिः जाता, हकारेण तत्र व्योमस्य उत्पत्तिः जाता इति प्रतिपादितं वर्तते। अत्र हल इति सूत्रस्य किं तात्पर्यम्? तत्रोच्यते तत्वातीतः परः साक्षी सर्वानुग्रह विग्रह अहमात्मा परो हल स्यात् इति शंभुस्थिरो दधे। यतो हि भगवान शिवः स्वकीयं स्वरूपम् आदाय ढक्का निनाद माध्यमेन एतानि 14 सूत्राणि उपदिदेश। तत्र हल सूत्रं कथम उपदिदेश इति विषये उच्यते। तत्वातीतः सर्वेभ्यः तत्त्वेभ्यः यः अतीतः वर्तते अर्थात निर्गुणः, यह सर्वेभ्यः तत्त्वेभ्यः अतीतः भवति स निर्गुणः भवति। एवं भूतः परः परब्रह्म साक्षी अर्थात यह तत्र संपूर्णां सृष्टिं विधाय तम अवलोकयति तस्य साक्षी भवति, तस्याः सृष्टेः साक्षी भवति। सर्वानुग्रह विग्रह सर्वेषाम् अनुग्रह विधानाय विग्रह स्वरूपम् अस्ति अस्य एवं भूतः परमात्मा सर्वानुग्रह कारक इत्यर्थः। स एव एतैः अकारात् आरभ्य हकार पर्यंत वर्णैः अभिधीयते सः। अहमात्मा परो हल, अहमात्मा अह इति स्वरूपं परब्रह्मणः वर्तते। तस्य परः तस्य बोधकः इदं हल इति सूत्रं वर्तते। इति सर्वं सर्वेभ्यः सर्वम् इति सर्वं सर्वेभ्यः सर्वेषां कृते वा तत्र उपदेशं विधाय भगवान शिवः तिरोदधे अंतर्धानं प्राप्तवान्। एवं रूपेण नंदिकेश्वरेण काशिकाख्यः ग्रन्थः विरचितः 14 सूत्रेषु विषये तेषां किं तात्विकं स्वरूपं तस्य व्याख्यानं विहितम्। अत्र एकः अपि विचारः कर्तुं शक्यते। अयं नंदिकेश्वरः कः? किं कश्चन तत्र सुधी विशेषः आहुषित कश्चन ऋषिः आहुषित भगवान शिवस्य प्रमुख गणः नंदिकेश्वरः। एते विकल्पाः अत्र भवन्ति। एतान् विकल्पान् आदाय समाश्रित्य यदा कश्चन विचारः क्रियते तो अत्र यः काशिका ग्रन्थः वर्तते तत्रापि यः अन्त्यः श्लोकः वर्तते तेन श्लोकेन किं स्पष्टं जायते? अहमात्मा परो हल स्यात् इति शंभुः तिरोदधे। यतो यदा सनकादि ऋषीन् उद्धर्तु कामः पाणिनिम् उपकर्तुं प्रकटितः भगवान शिवः
कथम एकाकी कुत्रापि गच्छेत् इति कृत्वा तस्य प्रमुख गणः नंदिकेश्वरः सहैव गच्छति सर्वत्र। भगवान शिवः नंदकेश्वरं विना न कुत्रापि गच्छति। भगवतः शिवस्य अन्यस्य वा कस्यापि देवस्य यत्र कुत्रापि भक्तानाम् उपरि कृपा विधातुं गमनं भवति तत्र भक्तानां समीपे एव ते गच्छन्ति, स्वकीयेन वाहनेन गच्छन्ति। अतएव यदा भगवान शिवः कुत्रापि गच्छति नंदिकेश्वरेण सहैव गच्छति। विष्णुः गरुडेन सह, ब्रह्मा तत्र हंसेन सह, इन्द्रः तत्र स्वकीयेन तत्र हस्तिना सह, यस्य सा हस्ति भवति। एवं रूपेण समेपि देवाः यत्र कुत्रापि गच्छन्ति स्ववाहनेन गच्छन्ति इति सामान्य रूपं वर्तते। तो सर्वमपि दृश्यं स्वचक्षुभ्यां नंदिकेश्वरः ददर्श। अतएव सर्वं सः वर्णितवान्। यतो हि सामान्याः जनाः ये सन्ति ते एतेषाम् अयुण प्रभृतीनां सूत्राणां यत् सामान्येन बोध्याः वर्तन्ते वर्णाः तेषां ज्ञानं तु भवितुमर्हति, किन्तु एते वर्णाः न केवलं वर्णानां बोधकाः, एतानि सूत्राणि न केवलं वर्णानां बोधकानि सन्ति अपितु संपूर्ण सृष्टेः स्वरूपस्य बोधकानि सन्ति इति चेत् भगवान् नंदिकेश्वरः न प्रतिपादयेत् तस्य ज्ञानं न भवितुमर्हति। एतत् गूढज्ञानं समसदृशानाम् अल्पबुद्धीनां कृते एषा नंदिकेश्वर काशिका अतीव सदुपयोगिनी वर्तते। यद्यपि एतस्य कीर्तनं कुत्रापि ऐतीय बोधकेषु ग्रंथेषु न प्राप्यते, अयं नंदिकेश्वरः कः इत्येवं रूपेण, किन्तु नंदिकेश्वर शब्द स्वयमेव स्वकीयं स्वरूपं भक्ति इति कृत्वा नंदिकेश्वरः कश्चन शिवगणात् भिन्नः न वर्तते इति वक्तुं शक्यते। अपि च तत्त्वातीतः परः साक्षी सर्वानुग्रह विग्रहः अहमात्मा परोहल स्यादिति शंभुस्थिरो दधे इति यत् कथनं वर्तते तत् एवं गायते कश्चन समीपस्थः एव जनः एवं भक्ति इत्यर्थः। यद्यपि इत्थमपि वक्तुं शक्यते, प्रायः पुराणकाराः कथाकाराः इत्थं वर्णयन्ति यत् मन्यते तत्र तस्मिन् समये वर्तन्ते, तेन रीत्या अत्र कश्चन नंदिकेश्वर नामकः कश्चन सामान्यः जनः एव एवं भूताः काशिका तत्र श्लोक एवं भूतानि श्लोकान् निर्माय एषः काशिका ग्रन्थः सम्पादितः रचितः तेन इति वक्तुं शक्यते। तथापि यदा कश्चित् दृढः प्रमाण विशेषः नोपलभ्यते तर्हि परंपरायां यद् वर्तते तस्यैव ग्रहणं करणीयम् इति कश्चन नियमः इति कृत्वा नंदिकेश्वर इत्यनेन भगवतः शिवस्य यः प्रधानगणः नंदिकेश्वरः तस्य ग्रहणं करणीयम् इति वक्तुं शक्यते। तो एवं रूपेण एतेषां विवेचनं सञ्जातम्। अधुना अस्माभिः तत्र पश्वसान्निकम् इत्यस्य अध्ययनं विहितं, प्रत्याहारान्निकस्यापि अध्ययनं विहितम्। अधुना तत्र तृतीयान्निके
यस्मिन् आह्निके बृहदिरादैच् इति सूत्राणां तत्र पाणिनिसूत्राणां विचारः भवति, तस्य विचारः। अत्र कश्चन विचारः अपि करणीयः वर्तते, यत् पूर्वं तत्र पशवसान्निकं वर्तते, अनन्तरं प्रत्याहारान्निकम्, अनन्तरं तत्र पाणिनिसूत्राणां विवेचनम् इति क्रमः कथं निर्धारितः वर्तते, किमर्थं तत्र अयं क्रमः आश्रितः? तस्य कारणम् इत्थं वर्तते यत् अनुबन्धचतुष्टयस्य विवेचनाय प्रथमम् आह्निकं वर्तते। तत्र अनुबन्धचतुष्टयानां विचारः, तस्य विषये अस्माभिः प्रतिपादितमेव पूर्वं। तत्र प्रयोजनानां विचारः, एवमेव तत्र अधिकारीयसम्बन्धः विषयश्च प्रयोजनम्, एतेषां समेषां विचारः वर्तते। विषयः शब्दः पूर्वं तत्र स्फोटात्मकः, एतस्य विचारः सञ्जातः। यतो हि व्याकरणस्य मुख्यः विषयः शब्दव्युत्पादनमेव इति कृत्वा तस्य स्वरूपं शब्दे भवति इति एवं रूपेण शब्दस्य विचारः, अनन्तरं प्रयोजनानां विचारः, विषयश्च प्रयोजनस्य विचारः भवति। अनन्तरं शब्दानां स्वरूपविषये, शब्दः कीदृशः, नित्यः वा अनित्यः वा, एतादृशः विचारः सञ्जातः। अनन्तरमेव तत्र यः तत्र अस्माकं मुख्यं प्रयोजनं शब्दानुशासनं रूपेण, यथा यत् व्याकरणं यद् वर्तते, व्याकरणपदार्थः कः। अनन्तरं तत्र ये वर्णाः सन्ति तेषां तत्र उपदेशविषये विचारः, शब्दानां प्रयुक्ताप्रयुक्तादिविषये विचारः, एते समेऽपि विचाराः तत्र विहिताः सन्ति। द्वितीय आह्निके एवढित् सूत्रादारभ्य तत्र झव इति सूत्रपर्यन्तं विचारः वर्तते। मन्ये सर्वेषु सूत्रेषु भाष्यग्रन्थः तत्र आसीत् इति वक्तुं शक्यते, किन्तु कालक्रमेण तत्र महाभाष्यग्रन्थस्य अनेके अंशाः अधुना न प्राप्यन्ते इति कृत्वा ते लुप्ताः। अतः साम्प्रतं यत् भाष्यं समुपलभ्यते तद् यमगणनं झव इति सूत्रं यावदेव वर्तते। अनन्तरं वृद्धिरादैच् इत्यस्य विचारः वर्तते। अत्र कश्चन नियमः, तत्र प्रकरणानन्तरम् अन्यस्मिन् प्रकरणप्रवेशविषये तत्र कश्चन विचारः भवति, यस्य सङ्गतिः इत्यर्थः क्रियते। अनन्तराभिधान प्रयोजक जिज्ञासा जनक ज्ञान विषय स्मरणानुकूल संबंधः संगति। अनन्तराविधान एतस्य अनन्तरम् एतस्य यद् विवेचनं तत् कथम् इति अभिधान प्रयोजक या जिज्ञासा, तादृश जिज्ञासा जनक ज्ञान विषयं यत् स्मरणं, तादृश स्मरण जनकः यः संबंधः स एव। यतो हि तत्र प्रयोजन ज्ञानं भवति। एवमेव तत्र अधिकारी विषयेपि तत्र साक्षात् विचारः तथा नास्ति। पस्वसान्निके कः अधिकारी भवति तस्य ग्रन्थस्य तत्र अध्ययने साक्षात् तथा कथनं तु नास्ति। न कश्चन एवं भूतः विचारः तत्र प्रदर्शितः भगवता भाष्यकारेण, तथापि तत्र प्रयोजन विचार समये अन्यत्र च तथा ज्ञानं भवति, जिज्ञासा उत्पादयन् तत्र विचारः पुनः सञ्जातः वर्तते। यत्र तथा प्रतिपादितं किं पुनरिदं व्याकरणम् अधिजिगांसमानेभ्यः प्रयोजनम् अन्वाख्यायते। इदं व्याकरणम्
अधिजिगांसमानेभ्यः प्रयोजनमाख्यायन्ते न पुनरन्यदपि किंचित ओम इत्युक्त्वा वृत्तांत सहर्षम इत्येवमादीन शब्दान् पठन् इत्येवं यह विचारः वत्ससान्निके संजातः तेन ज्ञायते यत् ये वेदाध्ययनं विधाय तत्र वेदार्थ विषये जिज्ञासवः ये सन्ति तएव एतस्य व्याकरणशास्त्रस्य भाष्यग्रन्थस्य वा अध्ययने अधिकारिणः भवितुमर्हन्ति। कृतवेदाध्ययन पूर्वक वेदार्थ जिज्ञासवः एतस्य व्याकरणस्य अध्ययने अधिकारिणः भवन्ति इति तथा वक्तुं शक्यते। किन्तु अनेन कथनेन एवं बहुतः जनाः वेदादिकं न पठितवन्तः प्रथमतः एव व्याकरणाध्ययने एव प्रवर्तन्ते ते कथम अधिकारिणः भवेयुः इति विषयेऽपि कश्चन विचारः करणीयः स्यात्। तदा उच्यते अनधीत वेदोपि वेदार्थं कथंचित् कर्तुमर्हति इति कृत्वा यह वेदार्थ जिज्ञासुः सन् तदर्थं यत्नवान् सोऽपि तथा एतस्य ग्रन्थस्य अध्ययनस्य अधिकारी भवितुमर्हति इति वक्तुं शक्यते। यतो हि सर्वाणि पदानि यानि सन्ति तेषां या आनुपूर्वी सा आनुपूर्वी वर्णान् विना न स्वस्वरूपं ग्रहीतुं क्षमा इति कृत्वा अयम् इत्यादि सूत्राणां विचारः विहितः इति कश्चन क्रमः। अनन्तरं तत्र वृद्धिरादेः सूत्राणां विचारः प्रवर्तते। अत्र यतो हि षोडश संगतिः वर्तते सप्रसंग उपोद्घातो हेत्वावसरस्तथा निर्वाहकैक्यकार्यैक्ये षोडश संगतिरिष्यते। तत्र प्रसंग संगतिः तु नास्ति, परन्तु अत्र कार्यकारणभावः वर्तते इति तत्र हेतुता वर्तते। यतो हि तत्र उपजीव्यं भवति चतुर्दश सूत्राणि, उपजीवकं भवन्ति वृद्धिरादि इत्यादि सूत्राणि। तो एतस्य अनन्तरम् अर्थात् तत्र प्रत्याहारान्निकस्य अनन्तरं यत् एतस्य तृतीयस्य आनिकस्य आरम्भः तत्र हेतुता संगति वक्तुं शक्यते। एवं तत्र संगतेः विचारः भवति। अत्र तृतीये पादे वृद्धिरादैच् इति प्रथमं सूत्रं विचारितं वर्तते। यतो हि प्रथमं तत्र यत् आदि सूत्रं तस्य विचारः आवश्यकः इति कृत्वा एतस्य विचारः भवति। अतः वृद्धिरादैच् इति सूत्रम् अत्र पठितमस्ति। वृद्धिरादैच् इति सूत्रस्य तत्र भूमिका विषये किंचित् अन्यस्य विषये किमपि कथनं कैयटस्य नास्ति, किन्तु नागेशभट्टः एतस्य विषये तत्र प्रतिपादयति। सः कथयति द्विपदं सूत्रं कृतम् अनयोः साधुत्वम् इति भाष्यदर्शनात् अन्यथोद्देश्यानेकत्वात् वृद्धिशब्दस्य आवृत्तिर्वाक्यार्थबोधाय कार्या स्यात्। द्वन्द्वे च समाहारस्य एकस्य उद्देश्यस्य शब्दतः संभवात् तां विनापि सिद्ध्यति। न च समाहारे टच प्रसंगः समासान्त विधेरनित्यत्वात् प्रतेरंश्वादयः इति सूत्रे अश्वादिगणे राजन शब्द पाठात् लिंगात्
अन्यथा राजः इति टचा सिद्धे किं तेन यद्वा पदत्रयं पश्पसायां भाष्ये वृद्धि आत ऐच इति पद विभाग दर्शनात् वृद्धि शब्दस्तु आवृत्त्यायोज्यः अत्र पक्षे अनयोः इति भाष्यं खण्डयोरित्यर्थः एवं रूपेण तत्र विचार्य द्विपदं सूत्रं वृद्धिः इति एकं पदम् आदैच इति पृथक् पदम् इति तत्र अनेन तत्र साधु भवति एवं रूपेण तत्र भाष्ये क्वचित् कथितमस्ति अन्यथा उद्देश्यस्य अनेकत्वात् यतोहि अत्र आदैच निष्ठ उद्देश्यता निरूपित वृद्धिनिष्ठ विधेयता तर्हि उद्देश्यत्वेन एकपदत्वं भवतु एवमेव तत्र विधेयत्वेनापि एकं पदं भवति इति कृत्वा अत्र द्विपदं सूत्रं इति कृतम् अन्यथा तत्र यदा उद्देश्यानि अनेकानि स्युः तर्हि तत्र कुत्र वृद्धिशब्दस्य उपस्थितिर्भवति इति कृत्वा अत्र तथा कृतं वर्तते तो वृद्धिशब्दस्य आवृत्तिः वाक्यार्थबोधाय कार्या स्यात् अन्यथा किं स्यात् वृद्धिशाब्दः आत् इत्यस्य वृद्धिसंज्ञा भवति ऐच इत्यस्य वृद्धिसंज्ञा भवति एवं रूपेण वारद्वयं वृद्धिशब्दः प्रयुक्तः भवेत् अतः तत्र अत्र पदद्वयम् इति स्वीक्रियते तत्र एकः दोषः आगच्छति चेत् पदद्वयं स्वीक्रियते तर्हि आदैच इति पदत्वज्ञाने अत्र समासः करणीयः स्यात् आच्च ऐच्च तत्र कः समासः भवेत् इतरेतर द्वन्द्वश्चेत् क्रियते तर्हि आदैचौ इति स्यात् अत्र पदं तु आदैच वर्तते अतः समाहारद्वन्द्वः चेत् क्रियते तत्र अत्र चान्तत्वात् अत्र टच समासान्त प्रत्ययः स्यात् येन वृद्धिरादैच इति स्वरूपं स्यात् वृद्धिराज इति स्वरूपं न स्यात् तदा उच्यते समासान्त विधेरनित्यत्वात् समासान्त विधिः अनित्यः वर्तते अत्र अनित्यत्व किं प्रमाणं तो प्रत्ययरश्वादयः इस सूत्रे अश्वादिगणे राजन शब्दस्य पाठात् अत्र तत्र पाठ सामर्थ्यात् ध्यायते समासान्त विधिरनित्यः अन्यथा अश्वादिगणे राजन शब्दस्य पाठात् तत्रैव समासान्त कार्यं स्यात् राजः सखव्यष्टचित् सूत्रे राजन शब्दस्य यः पाठः वर्तते सः पाठः व्यर्थः स्यात् तो अत्र अथवा तत्र राजः सखव्यष्टचित् सूत्रेण टच प्रत्यये सति तस्य स्वरूपं स्यात् तत्र प्रत्ययरश्वादयस्य सूत्रे अश्वादिगणे राजन शब्द पाठः कथं वर्तते सः पाठः व्यर्थः सन् प्रतिपाद्यते समासान्त विधिरनित्यः एव अथवा अत्र समास एव नास्ति पदत्रयमत्र वर्तते वृद्धिः आत् ऐच् इति पदत्रयम् तर्हि वृद्धिः पदं तु एकमेव उद्देश्यं तत्र द्विविधम् आत् इति ऐच् इति विधेयः वृद्धिशब्दः एकाकी वर्तते कथं ज्ञानं स्यात् अतः वृद्धिशब्दः तत्र आवृत्यते तेन आत् वैद्धिः आत् वृद्धिः ऐच् वृद्धिः आत् इत्यस्य वृद्धिसंज्ञा भवति ऐच् इत्यस्य वृद्धिसंज्ञा भवति एवं रूपेण तत्र समाधानं देयं तर्हि अनयोः यत्कथनं भगवता भाष्यकारस्य वर्तते तर्हि तस्य संगतिः कथं स्यात् इत्यस्मिन् विषये कृतमनयोः साधुत्वम् इत्यत्र भाष्यकारस्य अनयोः इति पदं वर्तते अनयोः पदयोः यथा पदद्वयं क्रियते वृद्धिः इति एकं पदम् आदेश इति एकं पदं तो कृतम् अनयोः साधुत्वम् इति अनयोः इति पदेन तत्र वृद्धिपदस्य आदेशपदस्य ज्ञानं भवति तर्हि कथम् अत्र पदत्रये अनयोः इति तस्य संगतिः स्यात् इति प्रश्नः तदा उच्यते
अत्र अनयोरिति भाष्यं खण्डयोः इत्यर्थः। एकः खण्डः उद्देश्यात्मकः आदैच इति, अपरः खण्डः विधेयात्मकः वृद्धिः इति। एवं रूपेण खण्ड तत्र अनयोः खण्डयोः उद्देश्य विधेययोः एवं रूपेण तत्र भाष्यस्य संगतिः भवितुमर्हति। एवं कश्चन विचारः तत्र स्वरूप विषये नागेशभट्टेन कृतः वर्तते। अग्रे तत्र अत्र व्याख्यान विषयेपि किञ्चित् चिन्तनं वर्तते। व्याख्यानं किं कथ्यते? पदच्छेदः पदार्थोक्तिः विग्रहो वाक्ययोजना आक्षेपश्च समाधानं व्याख्यानं षड्विधं मतम्। पदच्छेदः पूर्वं भवति, अतएव द्विपदं सूत्रमिति उक्तं भवति। पदार्थोक्तिः पदस्य विग्रहानन्तरं पदार्थानां किं स्वरूपं तत् उच्यते। अनन्तरं तत्र चेत् तद्वाक्यं यद् वर्तते ससन्धि भवति चेत् तर्हि तत्र विग्रहः कः, पुनः वाक्यस्य योजना कथं क्रियते, तस्मिन् विचारे के आक्षेपाः भवन्ति, तेषाम् आक्षेपानां समाधानं कथं भवति, एतत् सर्वं व्याख्याने क्रियते। अतः व्याख्यानं षड्विधं भवति। तो तदेव व्याख्यानम् एतेषां सूत्राणां महामहोपाध्यायेन कैयटेन महामहोपाध्याय नागेशेन च कृतं वर्तते। तेषां तद्रीत्या अध्ययनं वयं कुर्मः। समयस्य अधिकत्वात् तत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।